अयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका लता। आदौ मुख्य वार्ताः। देशे साम्प्रतं यावत् पञ्चपञ्चाशत् लक्षोत्तर षड्विंशति कोटितः अपि अधिकाः जनाः सूच्यौषधं स्वीकृतवन्तः। अधुनावधि प्रायः सप्तसप्तति सहस्राधिक सार्ध चतुः लक्ष मेट्रिक टनमितस्य गोधूमस्य क्रयणं विंशति सहस्रोत्तर अष्टचत्वारिंशत् लक्षाधिकाः कृषकाः लाभान्विताः जाताः। राजस्थाने पुनः संकटापन्नं गहलोत प्रशासनम्। अपि च केन्द्रीय मन्त्री नितिन गडकरी नागपुर हैदराबाद मार्गे नवनिर्मितस्य सेतोः उद्घाटनम् अकरोत्। श्रोतारः, कोरोना महामारीं विरुध्य देशः मिलित्वा युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, सूच्यौषधम् अवश्यं स्वीकुर्वन्तु। वार्ताः विस्तरेण। भारते साम्प्रतं यावत् पञ्चपञ्चाशत् लक्षाधिक षड्विंशति कोटि संख्याकेभ्यः जनेभ्यः कोरोना सूच्यौषधं प्रदत्तम्। केन्द्रीय स्वास्थ्य परिवार कल्याण मन्त्रालयानुसारं गतदिने त्रिषष्टि सहस्राधिक चतुस्त्रिंशत् लक्ष जनेभ्यः सूच्यौषधं प्रदत्तम्। अवधेयमस्ति यत् सूच्यौषधाभियानस्य इदं तृतीयं चरणं प्रचलति। प्रवर्तमाने रबीत्याख्ये विपणन सत्रे गोधूमस्य क्रयणं सुचारुतया प्रचलति। गतवर्षस्य अपेक्षया अस्मिन् वर्षे साम्प्रतं यावत् 13% अपि अधिकस्य गोधूमस्य क्रयणं विहितम्। न्यूनतम समर्थन मूल्ये प्रवर्तमानेन क्रयणेन 20,000+ अष्टचत्वारिंशत् लक्ष संख्याकाः कृषकाः लाभान्विताः जाताः। एवमेव धान्यस्य क्रयणे अपि विगतवर्षस्य अपेक्षया 12% वृद्धिः अंकिता। राजस्थानस्य सत्तारूढे कांग्रेसदले मिथः प्रवर्तमाना अशान्तिः नैव अवसानम् इति अशोक गहलोत सचिन पायलट इति द्वयोः मध्ये मन्त्रिमण्डल विस्तारम् अधिकृत्य कलहः भवति। अवधेयमस्ति यत् सचिन पायलट प्रशासने पदम् इच्छति, परं अशोक गहलोतः एतन्नैव इच्छति। एतत् सर्वं जनता पश्यति। भाजपा दलस्य राष्ट्रिय प्रवक्ता जयपुर ग्रामात् सांसदः कर्नल राज्यवर्धन सिंहः वदति यत् कांग्रेस दलस्य पारस्परिक राजनैतिक संकटेन राज्यम् अपराध श्रेण्याम् इदानीं प्रथमे स्थाने वर्तते। केन्द्रीय मार्ग परिवहन राजमार्ग मन्त्री नितिन गडकरी अद्य नागपुर जनपदस्थे नागपुर हैदराबाद मार्गे सेतोः उद्घाटनं कृतवान्। बुटी बोरी स्थले नवनिर्मितः अयं सेतुः 1.69 किलोमीटरमितः लम्बायमानः अस्ति। अथ 70 कोटि मूल्यव्ययेन सेतुरयं निर्मितः अस्ति। सेतोः उद्घाटनस्य अवसरे श्री गडकरी उक्तवान् यत् एतेन पदक्षेपेण यातायातः अतोऽपि सरलः भविष्यति। मार्ग दुर्घटनासु अपि अल्पता तेन समाश्वासिता। अन्ते मुख्यवार्ताः पुनरेकवारं श्रूयन्ताम्। देशे साम्प्रतं यावत् पञ्चपञ्चाशत् लक्षोत्तर षड्विंशति कोटितः अपि अधिकाः जनाः सूच्यौषधं स्वीकृतवन्तः। अधुनावधि प्रायः सप्तसप्ततिसहस्राधिक सार्ध चतुः लक्ष मेट्रिक टनमितस्य गोधूमस्य क्रयणं जातम्। विंशति सहस्रोत्तर अष्टचत्वारिंशत् लक्षाधिकाः कृषकाः लाभान्विताः जाताः। राजस्थाने पुनः संकटापन्नं गहलोत प्रशासनम्। केन्द्रीय मन्त्री नितिन गडकरी नागपुर हैदराबाद मार्गे नवनिर्मितस्य सेतोः उद्घाटनम् अकरोत्। इति वार्ताः।